एकोनविंशः सर्गः राघवेणाभये दत्ते सन्नतो रावणानुजः विभीषणो महाप्राज्ञो भूमिं समवलोकयत् खात्पफाथावणिं हृष्टो भक्तैरणोचरः सः सतो रामस्य धर्मात्मा निपपात विभीषणः पादयोर्निपपाताथ चतुर्भिः सह रक्षसैः अब्रवीच्च तदा वाक्यं रामं प्रति विभीषणः धर्मयुक्तं च युक्तं च साम्प्रतं सम्प्रहर्षणम् अनुजो रावणस्याहं तेन चास्म्यवमानितः भवन्तं सर्वभूतानां शरण्यं शरणं गतः परित्यक्ता मया लङ्का मित्राणि च धनानि च भवद्गतं हि मे राज्यं जीवितं च सुखानि च तस्य तद्वचनं श्रुत्वा रामो वचनमब्रवीत् वचसा सान्त्वयित्वैनं लोचनाभ्यां पिबन्निव आख्याहि मम तत्त्वेन रक्षसानां बलाबलम् एवमुक्तं तदा रक्षो रामेणाक्लिष्टकर्मणा रावणस्य बलं सर्वम् आख्यातुमुपचक्रमे अवध्यः सर्वभूतानां गन्धर्वोरगपक्षिणां राजपुत्रदशग्रीवो वरदानात् स्वयंभुवः रावणानन्तरो भ्राता मम ज्येष्ठश्च वीर्यवान् कुम्भकर्णो महातेजाः शक्रप्रतिबलो युधि रामसेनापतिस्तस्य प्रहस्तो यदि ते श्रुतः कैलासे येन समरे मणिभद्रपराजितः बद्धयुगोधाङ्गुलित्राणस्त्वध्यकवचो युधि धनुराधाय यस्तिष्ठन् न दृश्यो भवतीन्द्रजित् सङ्ग्रामे सुमहद्व्यौहे तर्पयित्वा हुताशनम् अन्तर्धानगतश्रीमान् इन्द्रजिद्धन्ति राघव महोदर महापार्श्वै सक्षश्चाप्यकम्पन्नः अनीकपास्तु तस्यैते लोकपालसमायुधि दशकोटिसहस्राणि रक्षसां कामरूपिणां मांसशोणितभक्ष्याणां लङ्कापुरनिवासिनां सत्तैस्तु सहितो राजा लोकपालानयोधयत् सह देवैस्तु ते भग्ना रावणेन दुरात्मना विभीषणस्य तो वचस्तच्छ्रुत्वा विभीषणस्य तो वचस्तच्छ्रुत्वा रघुसत्तमः अन्वीक्ष्य मनसा सर्वं इदं वचनमब्रवीत् यानि कर्मापदानानि रावणस्य विभीषण आख्यातानि च तत्त्वेन ह्यवगच्छामि तान्यहम् अहं हत्वा दशग्रीवं सप्रहस्तं सहात्मजम्
राजानं त्वां करिष्यामि सत्यमेतच्छृणोतु मे। रसातलं वा प्रविशेत् पातालं वापि रावणः, पितामह सकाशं वा न मे जीवन्विमोक्ष्यते। अहत्वा रावणं संख्ये सपुत्रजनबान्धवम्, अयोध्यां न प्रवेक्ष्यामि त्रिभिस्तैर्भ्रातृभिशपे। श्रुत्वा तु वचनं तस्य रामस्याक्लिष्टकर्मणः, शिरसा वन्द्यधर्मात्मा वक्तुमेवं प्रचक्रमे। राक्षसानां भदे साह्यं लंकायाश्च प्रदर्शने, करिष्यामि यथा प्राणं प्रवेक्ष्यामि च वाहिनीम्। एते ब्रुवाणं रामस्तु परिष्वज्य विभीषणम्, अब्रवील्लक्ष्मणं प्रीतः समुद्राच्चलमाणय। तेन चेमं महाप्राज्ञमभिषिञ्च विभीषणं, राजानं रक्षसां क्षिप्रं प्रसन्ने मये मानद। एवमुक्तस्तु सौमित्रे अभ्यषिञ्च विभीषणं, मध्ये वानरमुख्यानां राजानं राजशासनात्। तं प्रसादं तु रामस्य दृष्ट्वा सद्यप्लवङ्गमाः, प्रचुक्रुशोर्महात्मानं साधु साध्विते चाब्रुवन्। अब्रवीच्च हनुमांश्च सुग्रीवश्च विभीषणं, कथं सागरमक्षोभ्यं तरामकरुणालयम्। सैन्ये परिवृता सर्वे वानराणां महौजसाम्, उपायैरभिगच्छाम यथा नदनदीपतिं। तराम तरसा सर्वे ससैन्या वरुणालयम्। एवमुक्तस्तु धर्मात्मा प्रत्युवाच विभीषणः, समुद्रं राघवो राजा शरणं गन्तुमर्हति। खाणितसगरेणायम् अप्रमेयो महोदधिः, कर्तुमर्हति रामस्य ज्ञाते कार्यं महोदधिः। एवं विभीषणेनोक्तो राक्षसेन विपश्चिता, आजगामाथ सुग्रीवो यत्र रामः स लक्ष्मणः। ततश्चक्यातु मारेभे विभीषणवच शुभम्, सुग्रीवो विपुलग्रीवः सागरस्योपवेशनम्। प्रकृत्या धर्मशीलस्य रामस्याप्यरोचत, स लक्ष्मणं महातेजाः सुग्रीवं च हरीश्वरम्। सत्क्रियार्थं क्रियादक्षं स्मितपूर्वमभाषत, विभीषणस्य मन्त्रोऽयं मम लक्ष्मण रोचते। सुग्रीवपण्डितो नित्यं भवान् मन्त्रविचक्षणः, उभाभ्यां सम्प्रधार्यार्थं रोचते यत्तदुच्यताम्। एवमुक्तौ ततो वीरावुभौ सुग्रीवलक्ष्मणौ, समुदाचारसंयुक्तं जिदं वचनमोचतुः। किमर्थं नौ नरव्याघ्रनस्प्रोचिष्यति राघव विभीषणेन यत्तोक्तम्।
अस्मिन् काले सुखावहम् अभद्वा सागरे सेतुं घोरेऽस्मिन् वरुणालये लंका नासाधितुं शक्यासेन्द्रैरपि सुरासुरैः विभीषणस्य शूरस्य यथार्थं क्रियतां वचः अलं कालात् ययं कृत्वा सागरोऽयं नियोज्यताम् यथा सैन्येन गच्छाम पुरीं रावणपालिताम् एवमुक्तकुशास्तीर्णे तीरे नदनदीपतेः संविवेश तदा रामो वेद्यामिव हुताशनः इत्यर्षे श्रीमद्रामायणे वाल्मीकि युद्धकाण्डे एकोनविंशः सर्गः।